क्षीरयुगोऽभिराम् मौलिबद्धेन्दुरेखाम् शङ्खं चक्रं कृपाणं केशवकरैरुदोहन्तीं त्रिनेत्रां सिंहासनाधिरूढा त्रिभुवनमभिडा तेजसा पूरयन्तीं दुर्गां जयाख्यां त्रिरसपरिवृतां सेवितां सिद्धिकामिं ॐ विष्णु पुण्याहं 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 विज्ञापयामि चेताम् गोब्राह्मणेभ्यः शुभं राज्ञप्रधानं स्मृतिर्भवतु नागस्य पुत्रः शिवान्यसं धीरवर्मणः तस्य अभीष्टसिद्धिपूर्वशरीरारोग्यार्थं रवि चन्द्रमङ्गलबुध बृहस्पति शुक्र शनि राहु केतूनां मध्ये ये ये ग्रहारिष्टखण्डनार्थं सर्वबाधाप्रशमनार्थ सकलैश्वर्यप्राप्तिपूर्वकस्य ध्यानध्यातव्याः तथा पूजा कर्मारम्भ क्रियते इत्यादि। ॐ तदा तदा तारवारग्रहणक्षेत्राणाममृतयोगस्तु सर्वे नवग्रहाः सम्यग्रूपेण एकादशस्थापदा भवन्तु। शुभं भवतु, शुभं भवतु, शुभानिर्भवतु। ॐ तङ्गन्धर्वाखनगस्तामिन्द्रस्ता बृहस्पतिस्तमसति सोमराज विद्वानपादमुच्यत अंशुनात् अंशो वृच्यतां वरुषा वरुगन्धस्ते सममपतु रसाय चिन्तकचिकतमोषि कस्मित्वा कायतासु शोकसु मङ्गलं सत्यराजं शिष्यदेवलक्ष्मी सपत्न्याः रात्रि पार्श्वनक्षत्राणि रूपविष्णुव्यातं विष्णुमिषाणममेषाण सर्वलोकमिषाणं सर्वसुरभ्यवर्मर्दनं भवति परम वा एष गन्धः सर्वं सुरभिर्मर्दनं गन्धनैवेन वेतत विसिञ्चति अथ सुमङ्गलनामादमामन्त्रायते प्रियङ्कर श्रेयस्कर भयस्करेति ब्रह्मा प्रसूत कल्याणी मानुषी वाचं वदानिति। ॐ मातृ भारती गङ्गा यमुना च सरस्वती श्वेतगङ्गा च कौशिकी। ॐ सहस्रपुरुषः सहस्रपाः भूमिं सर्वतः स्फुटात्मतिष्ठदसंगुणं पुरुष एवेदं सर्वं यद्भूतं यच्च भाव्यमुतामृतशेषान् यदन्येनात्रोहति एतावानस्य महिमा पुरुषः पादस्य विश्वाभूतानि द्वारस्य मृतं दिवि त्रिपादोर्ध्व उदेति पुरुषः पादस्य अरुणः ततो विष्णुशासनमश्नभिः ततो विराजः यतो विराजो अधिपुरुषः शय्यापतिरिजदसाधिमन्त्रः तस्माज्ञाः सर्वभूतः संवृतं पुरुषदाजं वसुष्टाचक्रे नारायणक्रमस्य देवस्वामिज्ञाः सर्वभूतः रुचः सामानि जगिरे छन्दागुषि जगिरे तस्मादजात तस्मादस्य अजान्तजे किञ्चु भूया ततः गावो जगिरे तस्मात् संजाता तं यज्ञं बहिरस्ति प्रोक्षण पुरुषं जातमग्रतः तेन देवावन्तः साधहारुषयस्य यतपुरुषं मुखं किमस्यासीत् किं वा उपादा उच्यते ब्राह्मणस्य मुखमाशीर्वहुराजन्यप्रदः गुरुतदस्य यद्वेषं शूद्रो जातः चन्द्रमामनुषो जातः सख्यो शौर्यो जातः श्रोत्रद्वायस्य प्राणस्य मुखदग्निरदायत नाभ्या आसीदन्तरिक्षं शिष्णदोषमृतता लोकमाकल्पयन् यत्पुरुषेण हिंसाहरणयोस्तन्वतः वसन्तोषास्यजङ्ग्रस्मद्वस्त्रतै सप्तशासनपरिधाय स्त्री सप्त समेधः बृहद्भाग्यं तनः अवर्णं पुरुषं वशं यज्ञेन यज्ञमयजन्तदेवस्थानि धर्माणि प्रथमन्यासं तहनाकहमेमानस्य चन्द्र यत्र। पूर्वे साध्याः सन्ति देवाः अद्भिर्संवृतं पृथिवीरसहसविशतं समर्थताग्रे तस्य द्रष्टाविदं मृतस्य देवतमाजनमग्रे वेदाहमेदं पुरुषमहं धर्मविद्यग्रहणं तमसः पुरस्तात् त्वमेव विदित्वादिमृतमिति प्रजापतिश्चरति गर्भ्यं प्रजामावजाविजायते तस्यायुन्ति पश्यन्ति धीरास्त्र ततस्तूर्ध्वना विश्वा यो देवेभ्याधिपतिद्वानं कुरुत गुरुदेवजातं रुद्राय ब्रह्मयो रुचं ब्रह्मं जनं तदेव अग्रे तदब्रह्मस्तिवो ब्राह्मोद्यातस्य देवासन्नसि शिशते लक्ष्मी सर्वरात्रिवार्षणित्राणि रूपमस्नुगातमिष्णुमैषाण सर्वलोकमैषाण बहस्तन्तुरसमायुक्तं लोकलज्जानिवारणे शुद्धस्फाटिकसङ्काशं गृहाण परमेश्वरी।